बीजापूर्वदेक्षुकारमुकुरुजा चक्राब्जपाशोत्पलव्रीयग्रस्वविषाणरत्नकलशप्रवृत्त्यत्कराम्बुधः ये यो वल्लभया समदमकरया सृष्टोत्कलदभूषया विश्वोत्पत्तिविपत्तिसंस्थितिकरो विघ्नेशैष्टार्धदः धवलनलिनराजतचन्द्रमध्ये निषण्णङ्करधृतवरपाशं साभयं साङ्कुशं च अमित बभुषविन्दक्षीरवर्णं तनित्यं प्रणमति तोरबन्धं मङ्कुशं वादयन्तं वादयन्तं गलदमृतरसार्द्रं चन्द्रवदनेत्रं स्वकरकलितमुद्रावेदपाशाब्जालां मुद्रा मुक्ता गौरमीशं नमामि। ये यत्र PDF न दृश्यते नहीं तो रामसलाई जी आगत भगवान जी तस्य ग्रन्थकर्तुः जी केचन नृसिंहानन्दनाथः महाभागः आसीत्। विद्यानां च मनूनां च मनुसंख्यानां च विद्यानाम् उपदेष्टा जयतितरां नरसिंहानन्दनाथ गुरुः वरिवस्य रहस्याख्यो ग्रन्थः यः स्वेन निर्मितः तत्र दुर्घट शब्दानां अर्थः संक्षिप्य कथ्यते। इदानीं प्रथमे तु ग्रन्थकर्तुः एव तावत् प्रशस्तिः वर्तते। मंगलाचरणम् अस्ति प्रथमे अंशे। प्रह्लादाविष्टदाने विबुधसमुदयस्तूयमानापदाने दोषक्षोणी प्रविलसितपरा ओवलक्षेत्रगर्भात् प्रादुर्भूते हिरण्यात् विरदमतिमधध्वान्ततन्त्रं निहन्तं धीरैः शास्त्रियो नो मम भुवनगुराौ अस्तु भक्तिर्नृसिंहे। अत्र श्लेषः वर्तते। नृसिंहानन्दनाथ नाम कश्चित् सिद्धः आसीत्। स एव इदानीं नृसिंह इति रूपेण अभिष्टूयते अनेन वरिवस्य रहस्यकारेण। अग्रे क्रियताम्। प्रह्लादोदैत्यस्य यावत्तु बहुविस्तरः वर्तते। केषाञ्चिदेव आप्राचः कामरूपात् द्रोणसुतनदप्लावितात् आप्रतीचो गान्धारात् सिन्धुसान्द्रात् रघुवरर्जितात् आचसेतोरवाचः आकेदारात् उदीच तुहिनगिहनतः सन्ति विद्वत्समाजाः ये ये तानेष यत्नः सुखयतु समजान् कष्टमत्कर्तुमीष्टे। अत्र अधिकारी इत्यस्य निरूपणं क्रियते। कः अस्मिन् शास्त्रे अधिकृतः। ये केचन विद्वांसः सन्ति ये प्राचः कामरूपात् नाम कामरूपो प्राग्ज्योतिष्पुरात् प्रतीचिं पश्चिमतः द्रोहिणसुतनदप्लावितात् प्रतीचो कामरूपात् द्रोहिणसुतः ब्रह्मपुत्रात् पश्चिमतः गांधारात्, ये काबुल गांधार इति प्रसिद्धम अफगानिस्तान इति सम्प्रति यस्य संज्ञा वर्तते। गांधारात् सिन्धोः रघु ततः आरभ्य प्राच्यां दिशि सिन्धुसान्द्रात् सिन्धोः यत्र सिन्धुः वर्तते धनुष्कोडी इति स्थाने ततः रघुवरविरचात् भगवतः श्रीरामस्य विरचितात् सेतोः अवाचः अर्थात उपरि किं नाम उत्तरस्यां दिशि आकेदारात् उदीच्यद्वैनगहनतः केदार प्रभृतिभ्यः हिमालयम् आरभ्य और दक्षिणस्यां दिशि सन्ति विद्वत् समाजाः। तत्र ये केचन विदुषां समाजः। अत्र विदुषाम् इति पदेन श्रीविद्योपासका एव अभिप्रेताः, न तु शिल्पादिज्ञानयुक्ते। तत्र उक्तं ललिता सहस्रनामिनी नामसु यत् विद्वत् शब्दः अत्र केवलं ये सविद्याकानां कृते एव सविद्याकेषु रूढि तर्क व्याकरणादिषु
तेषां गौणमेव, यतोहि एकदेशे कृतश्रमाः और अत्र ये श्रीविद्योपासकाः सन्ति ते प्राप्तव्ये परमप्राप्तव्ये निष्ठिताः सन्ति। तर्कव्याकरणादिषु शिल्पादिज्ञानेषु अपि विद्वत् शब्दः प्रयुक्तं, किन्तु तत् औपचारिकम् एव। तत् एकैकं कृत्वा तेषां मुख्यत्वं न भवति इति कृत्वा विद्युषां विद्योपासकानाम् एव समाजः इत्यादिना विद्वत् शब्दस्य उपासकपरतायाः त्रिशत्यां प्रदर्शनात् समजः पशुगणः। तो इमे एव मदीयया कृत्या इति अस्य ग्रन्थप्रणेतुः प्रतिज्ञा वर्तते कि तयेव सुखयतु। सुखस्तु अत्र आनन्दसम्प्लवः श्रीविद्योपास्तौ यदि विधिपूर्वकं क्रियते, यदि तत्तु शास्त्रे भक्तिभावपुरस्सरं जानतो जानतो वापि बलिपूजा तथा कृतं प्रतीच्यास्यामहं होमः वन्यहोमः तथा कृतम् इति लौकिकानां कृते वर्तते। यत् आत्मानन्दस्य यत् उल्लासः भवति तत् इहैव ऊहनीयम् इत्यादिना विद्वत् शब्दस्य उपासकपरतायाः त्रिशन्त्यां प्रदर्शनात्। विद्वत् शब्द श्रीविद्योपासकेषु एव रूढी भवति। कथं रूढी भवति? अन्यत्र तु भारती तस्य जिह्वाग्ररङ्गे नृत्यति, फलश्रुत्यां वर्तते न वा? भारती जी तस्य जिह्वाग्ररङ्गे नृत्यति नित्यशः। अनेन अन्येषाम् एकस्तु अत्र अस्य व्याख्यायामपि कथ्यते यत् श्रीविद्योपासकानां घोषणगुटिकावर्तन आयासमन्तरेणैव विद्या स्वयमेव स्फुरति। अन्यत्र तु बहु परिश्रमः अपेक्षः। तर्हि अपि विद्वत् शब्द कृतोपासीनानां कृते यद्वा विद्वत् शब्दः श्रीविद्योपासकानां उपासकेषु एव रूढिर्भवति, अन्यत्र तु गौणम् उपचारतां मात्रं। तद्व्यतिरिक्ताः ये अस्मिन् आर्यावर्त नाम्नि देशे तत्र सर्वे ब्राह्मणाः केवलं ये यस्माभिः पूजायारम्भे क्रियते या ब्रह्मलोकात् शेषात् लोकात् लोकपर्वतात् ये वसन्ति द्विजादेवाः तेभ्यो नित्यं नमः। नित्यं नमाम्यहम्। तत्सर्वं विघ्नप्रत्युहाय कश्चित् वर्षात् विघ्नादिकं न कुर्यात् तत् सर्वेपि नमस्क्रियन्ते। किन्तु विशेषतया अस्य ग्रन्थस्य प्रयोजनं केवलं श्रीविद्योपासनायां दीक्षितानां कृते। ते एव विद्वांसः। ते च अस्मात् क्षेत्रात् बहिर्भूता न। इदानीम् आरबिक् पारसिकेषु न्यूयार्क् इति देशे किञ्चित् श्रीविद्यामठं निर्मितम् इति श्रूयते कर्णपरम्परया। तत्रापि श्रीचक्रार्जनं भवति, सर्वविधं कोलाहलं भवति, किन्तु तत्रत्याः तत् केवलं दृष्टफलम् एव तावत्। तस्य केवलं दृष्टफलम् एव जनैः मन्त्रोच्चारणपूर्वकं किं पुष्पाक्षतप्रक्षेपः क्रियते, तत् केवलं दृष्टफलम् एव। वस्तुतः तु गान्धारात् पूर्वस्यां दिशि सिन्धोः और ब्रह्मपुत्रात् प्राग्ज्योतिषपुरात् पश्चिमतः केदारात् दक्षिणतः और हिमालयात् न ये सिन्धोः उत्तर इमे विद्वत् समाजाः सन्ति। ते तत्र सुखयतु। ये तान् एष यत्नः प्रणयनयत्नः तान् सुखयतु। समजाः पशवः, पशूनां समजः, अन्येषां समाजः। समाजान् कश्चमत्कर्तुं नष्टे। एको वर्तते आख्यायिका लोकभाषायां महिष्याग्रतः कश्चित् वीणवादनं कुर्यात् किमपि तस्य किमपि चमत्कार आनन्दः आह्लादः न वर्धते महिष्याः। एवमेव तत्र ग्रन्थप्रणयनं किं विफलम्। अग्रे कश्चमत्कर्तुमीष्टे सजयति महान् प्रकाशो यस्मिन् दृष्टे न दृश्यते किमपि कथमिव तस्मिन् ज्ञाते सर्वं विज्ञातमुच्यते। वेदे लिखितं कस्य एकस्य विज्ञानात् सर्वविज्ञानं कथं भवति इति श्वेतकेतो व्याख्याने
जी वर्तते। तो तत् पूर्वमेव अत्र निर्णितं स जयति महाप्रकाशः। स जयति महाप्रकाशः नाम जी स्वप्रकाशात्मसंविपेक्षया प्रकाशो यस्मिन् दृष्टे न दृश्यते किमपि सप्रकाशः केवल ज्ञप्तिमात्रत्वात् ज्ञेयवर्ज्यः, अर्थात तस्मिन् प्रकाशे चिन्मात्रत्वात् चैत्यं तत्र किमपि न दृश्यते। सकल दृश्यजातस्य तस्मिन् बाधा भवति। दृश्यं नाम इदङ्कारास्पदम्, इदङ्कारास्पदः यत्किमपि भवति कथमिव तस्मिन् ज्ञाते सर्वं विज्ञातम् उच्यते वेदे। वेदे लिखितं यत् तस्यैव महाप्रकाशस्य दृष्टे ज्ञाते नाम प्रत्यभिज्ञाते स्वात्मा भेदेन ज्ञाते अनात्मांशः तिरोदधाति तस्य ज्ञातेन स तु सर्वरूपः ज्ञप्तिमात्रः। अतएव तस्य सर्वरूपस्य सर्वनाम ज्ञप्तिमात्रस्य ज्ञानात् सर्वं ज्ञातं भवति। तत्र सुवर्णादि दृष्टान्तः वेदे प्रसिद्धः। जी जी न तत्र अत्र उपनिषद श्रुतयः दीयन्ते। जी सम्यक्। मूलम् आवश्यकानाम् एव तावत् टीका जी जी परिशील्यते। जी नैसर्गी स्फुरत्ता विमर्श एवमाह नैसर्गिकी स्फुरत्ता विमर्श रूपास्य वर्तते शक्ति प्रकाशम् अनुद्य इदानीं प्रकाश तस्य अविनाभाव भूता शक्तिः इदानीं विज्ञाप्यते। शक्तिः इदानीम् उच्यते तद्योगादेव शिवो जगदुत्पादयति पाति संहरति। शिवः तस्य शक्त्या विमर्श शक्त्याः योगादेव यदा शैवागमेषु विहितं विमर्श शक्त्या विना शिवे जडत्वं प्रसज्येत। शिवः स्वयं स्वात्मानं ज्ञातुं न अशक्ष्यत्। शिवः स्वयमपि स्वात्मानं जानाति, शक्तिं च जानाति और शक्ति कार्याणि अपि जानाति, ताश्च अधितिष्ठति। तत्सर्वं शक्त्याः संपृक्तः शक्त्याः संयुक्तः शिव विषयकम् एतत्। तस्यैकस्य शिवस्य मायिकगुणप्रोद्भासि भेदां पराम्। एकः अतीव विद्वान् आसीत् धर्मदत्त झा इति पदवाच्यः। तस्यैकस्य शिवस्य मायिकगुणप्रोद्भासि भेदां परां विश्वोत्पत्त्यवनक्षयक्षमतमां मूर्तित्रयीं तां नमः। भगवद्गीतायाः एका टीका वर्तते। मधुसूदन्याः मंगला एका टीका वर्तते। तस्याः टीकायां मंगलाचरणे वर्तते यापि स एव जगत् लय इत्यादौ समर्थः भवति इति प्रोक्तम्। जी जी नैसर्गिकी स्फुरत्ता तस्य विमर्श इहो उत्पादनादित्रयं तिरोधानानुग्रहयोरुपलक्षणं। जी नामेकदेशग्रहे नामग्रहणं भवति। ठीक है। श्लोक छन्दानुरोधेन अनेन केवलं कृतत्रयमेव तत्र अत्र निर्दिष्टम् अस्ति। सन्ति निर्दिष्टाः सन्ति किन्तु चतुर्थः पञ्चमश्च अनेनैव अन्तर्भूतम्। अस्य किञ्चित् व्याख्या परिशील्यते। तावश्यं विज्ञेया अस्य श्लोकस्य व्याख्या अस्य एतावदेव अस्य पूर्वं व्याख्या वर्तते। किञ्चित् अधिकम् इहोत्पादन अग्रे किञ्चित् उपरि क्रियते। नैसर्गिकी स्फुरत्ता विमर्शरूपास्य वर्तते शक्ति तद्योगात् जातम्। इममेव अर्थं श्लोकद्वयेन आह। नैसर्गिकी स्फुरत्ता विमर्शरूपास्य वर्तते शक्तिः तद्योगादेव शिवो जगदुत्पादयति पाति संहरति इति आर्य। नैसर्गिकी स्फुरत्ता अस्य स्फुरत्ता नैसर्गिकी नाम अकृत्रिमा। जी यथा अकृत्रिमा भवति नैसर्गिकी सा स्फुरत्ता अस्य विमर्शरूपिणी शक्तिः वर्तते प्रकाशात्मकस्य परमेश्वरस्य। तद्योगादेव शिवः जगदुत्पादयति संहरति तिरोदधाति अनुगृह्णाति च इति अधिकं योजनीयम्। जी सावश्या विज्ञेयत परिणामात् बहुदेशा अर्थमयी शब्दमयी चक्रमयी देहमयी अपि च सृष्टिः। सा शक्तिः विमर्शशक्तिः अवश्यमेव ज्ञेया। कामेश्वरः प्रकाशात्मा एवं श्री गुरुवक्त्राब्जात् ज्ञात्वा पूजा महाफला। प्रकाशः अर्थमयी चक्रमयी देहमयी अपि च सृष्टिः। एवं चतुर्विधा सृष्टिः वर्तते। अर्थमयी सृष्टिः खट्त्रिंशत् तत्त्वात्मिका
शब्दमयी जी वर्णात्मिका अकारादि जी अच स्वर व्यंजनमयी जी चक्रमयी जी जी सृष्टि बिंदुआदि क्रमेण बिंदु जी बिंदु त्रिकोण खटकोण दशार द्वय चतुर्दशार और अष्टार खोडसार भूपुर पर्यंतम चक्रमयी जी सृष्टि देहमयी सृष्टि अत्र एकस्तु रजाबिंदु संयोगात् पितुः पितरौ जी पितृभ्यः निर्मीयते जी सा सृष्टिः जी अपरा द्वितीया भवति सावित्रं जन्म जी द्वितीयं भवति सावित्रं जन्म तत् उपनयनादि संस्कार पूर्वकं सः आचार्यगर्भे तिष्ठति गायत्र्याः गायत्री अस्य माणवकस्य माता भवति आचार्यः ओङ्कारः प्रणवः वा पिता भवति एवं भवति द्वितीयं जन्म तृतीया सृष्टिः श्रीविद्योपासना सरण्यां दीक्षितानां भवति वाराही पितृरूपा वाराही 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 जी पितृरूपा चित्र रूपा। अच्छा पितृरूपा कुरुकुल्ला बलिदेवता माता कुरुकुल्ला बलिदेवता। बलिदेवता माता वाराही अत्र सर्व सत्र मात्र भावना क्रियते पितुः अत्र व्यापारः नास्ति कुरुकुल्ला जी बलिदेवता माता भवति वाराही पितृरूपा भवति उभयोः संघट्टेन उपासनात्मकं शरीरम् उत्पद्यते उभयोः जी संघट्टेन उपासनोपयोगी पूजा आदौ अधिकृतः शुद्धः परिष्कृतः संस्कृतः शरीरम् उत्पद्यते तृतीया देहमयी सूक्ष्मादि स्थूलान्ता सृष्टिः अब अत्र देहमयी नाम कारण इत्यपि केचन जनाः एवम् अपि अस्य अर्थः कुर्वन्ति कारणशरीरं स्थूलशरीरं भवति भूपुरम् आरभ्य अष्टदलपर्यन्तम् सूक्ष्मशरीरं अच्छा प्राणपुरेष्टात्मकं भवति षोडशार्धशार्द्वये तत्र प्राणात्मकः बुद्ध्यात्मकः शरीरः भवति बुद्ध्यात्मकः भवति अष्टारत्रिकोणपरिमितम् अष्टारत्रिकोण एवं जी स्थूल सूक्ष्म कारण शरीर रूपिणी अपि त्रिधात्मिका सृष्टिः शिवयोः प्रकाश विमर्शशक्त्याः स्फुरत्तात्मिका भवति तज्ज्ञानार्थम् उपाया जी विद्यालोके चतुर्दश प्रोक्ताः यत् सारभूतं परमात्मतत्त्वं सारः यद्वर्तते तस्य विज्ञानार्थं चतुर्दश लोके चतुर्दश विद्या वर्तते चतुर्दश विद्यानां चत्वारो वेदाः तेषाम् उपवेदाः उपवेदाः अन्ये खट अंगानि षट्शास्त्राणि पुराणी इतिहास और आगमः सर्वम् कर्म। आहत्य अष्टादश विद्यास्थानानि भवन्ति श्री जी सौन्दर्यलहर्या रीत्या यदालापादष्ट जी यदालापाद अष्टादश विद्या गुण अष्टादश गुणित गुणितविद्या परिणता जी यदा दत्ते दोषात् गुणमखिलमभ्यः पयैव पयैव किन्तु अत्र भावेन संकोच विकास इति न्यायेन चतुर्दश विद्या एव प्रोक्तम् जी तेष्वपि जी सारभूता वेदास्तत्रापि गायत्री तो सर्वेषाम् एव वेदानां सारः एवं प्राचाम् एवं सिद्धान्तितं प्राच्यैः यत् सर्वेपि वेदाः जी यत् किमपि ज्ञेयजातं भवति विद्याः वेदात् एव निर्गताः वेदा एव वेदः विद्या विद्या वेदाः एव विद्या मूलकाः चत्वारो वेदाः तेषामपि सारभूता वेदानां सारभूता गायत्री वर्तते त्रिपदी वेदत्रय्याः अन्तर्भावः त्रिपदी केचन वेदमाता इति अपि कथयन्ति वेदमाता इति पदेन अपि गायत्री भगवती निर्दिश्यते तन्त्राणां धर्मशास्त्रे अन्तर्भावः एवं तन्त्राणाम् एवं च न शिष्टकोपाधिः करणस्थ वार्तिक विरोधः शास्त्रपरिमाणानतिक्रमात् तो अत्र अष्टादश इति सन्ति आहत्य तत् अन्तर्भावः भवति केषाञ्चित् विस्तरेण तन्त्राणां धर्मशास्त्रे अन्तर्भावः क्वचित् उपाङ्गानि न गण्यन्ते अनेनैव चतुर्दश विद्यास्थानानि गणितानि तस्याः स्वरूपद्वितयं तत्रैकं
प्रपठ्यते स्पष्टं वेदेषु चतुर्षु परमत्यन्तं गोपनीयतरम्। गायत्री द्विधा भवति। यः यः परेति अस्माभिः मीमांसितं यत् मन्त्रा द्विधा मन्त्रा भवन्ति, लौकिकाः पारलौकिकाश्च। तत् वयं जी जी मातृकाचक्रविवेकस्य व्याख्यानावसरे तस्य विस्तारः भविष्यति। इदानीं द्विधा भवति जी सर्वेपि मन्त्रा। गायत्री लौकिकं भवति। गायत्री इति पदवाच्यं द्विजातिभिरुपासिता सा गायत्री लौकिका भवति। और द्वितीया गायत्री अत्यंत गुह्यं वर्तते। तज्जपस्तदर्थ भावना इति कृत्वा तस्य गायत्र्याः गायत्री उच्चारिते सति ब्रह्मचारी अवस्थायाम् अस्माकं स्वामिनः येषां सकाशात् अहं नैष्ठिकी दीक्षां प्राप्तवान् ते गायत्र्याः जी सपादकोटिपुरस्चरणं कृतवन्तः। एकवारं मे ओ मनसि स्फुरितं कि मया जपकाले वचोऽपि अहमपि गायत्रीम् अनुतिष्ठन् आसम्। तदानीं मया गुरवः पृच्छन्ति स्वामिनः अस्माभिः वचोऽपि उच्चार्यते भर्गो देवस्य धीमहि भर्गो किन्तु ध्यानं किं भवति? मया वाण्या एव आम्रीडनं क्रियते भर्गो देवस्य धीमहि भर्गो धीमहि धीमहि इति कृत्वा ते अस्ति तज्जपस्तदर्थभावनम्। अर्थभावनं वस्तुतः ध्यानमेव अपेक्षते। गायत्र्यान्तरभावः प्रत्यगात्मतत्त्वस्य ध्यानमेव तावत् गायत्र्याः सारांशः। आत्मचिन्तनमेव जी गायत्र्या अभिप्रेतं। तो चतुर्षु अपि परमत्यन्तं गोपनीयं नाम अस्य चतुर्थः पादः गायत्र्याः ये गोपनीयं भवति। मतान्तरे प्रथमः पादः धर्माय भवति, द्वितीयः अर्थस्य सम्पादयित्री, तृतीयः कामस्य, चतुर्थः मोक्षः चतुर्थेन पादेन सम्पाद्यते। अत्र केचन अस्य अर्थः भवति रजसः रजांसि लोकाः, परः लोकातीतः, असौ असौ नाम प्रणवः, असौ अतः ओम। अर्थात गायत्र्याः परमं तात्पर्यं सारः चतुर्थे पादे निगृहीतमस्ति। ये प्रायशः वानप्रस्था यतयः वा चतुर्थं पादम् उपासते। गायत्री ब्राह्मणे प्रोक्तं तत्र तस्याः उपस्थानं गायत्र्यस्य एकपदी द्विपदी किं भवति? मोहित बाबू, मोहित बाबा, मोहित जी, दिवाकर जी जानात गायत्र्याः माध्यन्दिनीय शाखीयैः यत् उपस्थानं क्रियते तस्याः उपास्थानं स्मर्यते दिवाकर जी? एकपदी द्विपदी त्रिपदी गायत्रस्य एकपदी द्विपदी त्रिपदी चतुःपदी पद्यसे नहि पद्यसे नमस्ते तुरीयाय दर्शताय पदाय परो रजसे सावो मा प्रापदिति। तो अनेन काम्यप्रयोगे यो अनेन यदि अर्घ्यं दीयते यो यो दुषे मास्मै कामः समृद्धिः यः कश्चित् अस्माकं अस्मान् द्रुह्यति अस्माकं विद्विष्टस्य कामः मा समृद्धिः तस्य कार्यसिद्धिः मावु। तत्सर्वम् अतीव क्षुद्रं तुच्छं च वर्तते। किन्तु अस्य पारमार्थिकं रहस्यं असौ अतः ओम। अपरः अस्य व्याख्या वर्तते गायत्र्या असौ अवधः नाम द्विधा गायत्री भवति, द्विधा प्रणवः भवति। एकस्तु सवदः अपरः अवधः। सवदः भवति यत् कंठतालु संयोगेन वायुः प्राण अग्नि कंठतालु इत्यादि संयोगेन और प्रयत्नादि पूर्वकं यस्य उच्चारणं भवति वैखर्यां तस्य सवदः इति संज्ञा क्रियते। यत् उच्चारयितुं वैखरी उपांशुना वैखर्या उपांशुना वा उच्चारयितुं शक्यः सवदः। तदतीतः तद्व्यतिरिक्तः अवधः। अवधः नाम यः प्रयत्नं विनापि स्वरसतोपि ओम इत्यन्तरनदनियतं यप्रतिप्राणिशब्दो वाणी यस्मात् प्रसरति परा शब्दतन्मात्रगर्भः प्राणापानौ वहति च समौ यो मिथो ग्रास सत्तो देहस्थं तं सवधि परमादित्यमाद्यं प्रपद्ये। ये सर्वेषु प्राणेषु मुख्यतया मनुष्येषु तेषु अपि संस्कृतेषु द्विजातिषु तेषाम् अन्तःकरणे सदैव स्वरसतः अपि उच्चारणकरणप्रयत्नादि विना एव अस्य उच्चारणं भवति। तस्य अवधः इति संज्ञा क्रियते। तो
तो द्विधा भवति अवदः सवदः परो रजसे असौ अतः अवदः अतः ओम। तो ये गुह्यतरा चतुर्थः पादः भवति। यथा तुरीयपाद अस्य तुरीयपादः इति चतुर्थश्चरणं तु अस्पष्टं अस्पष्टम् इत्यर्थः ये मया स्पष्टीकृतम्। अस्पष्टम् अत्र निगूढस्य अभिप्रायेऽपि भवति। यतो यस्मै कस्मैचित् न दीयते चतुर्थः पादः। यद्यपि तन्त्रराजादौ सौन्दर्यलहर्यां च आदिविद्याया एव प्रथम उद्धारो दृश्यते, श्रीविद्यै तु मन्त्राणां तत्र कादिर्यथा परा इति वचनात्। सौन्दर्यलहर्यां तु मन्ये आदौ कादि इत्यस्यैव कामो योनिः कमला वज्रपाणिः गुहा हजामादर्श्वाभ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुचैष विश्वमादादिविद्योम् इत्यनेन कादिविद्यायाः एव प्रथमा वर्तते। शिवशक्तिः कामः क्षितिरथरविशीतकिरणः अनेन कादिविद्याया उतार हादिविद्याया स्मरं योनिं त्रितयमिदमादौ तव मनो निधायेके नित्ये। अत्र स्मरं योनिं लक्ष्मीम् इत्यनेन हादिविद्याया उतारः क्रियते इति वचनात् षोडशी घटकत्वात् यदक्षरैकमात्रेऽपि ये संपूर्णं किं वर्तते। यदक्षरैकमात्रेऽपि संसिद्धे स्पर्धते नरः। यदक्षरैकमात्रेऽपि शंकरानलविष्णुभिः समाधारम् इत्यादि रहस्यार्थ प्रतिपाद्य अक्षरशालित्वात् त्रिशत्याम्बस्या एवादरात् च त्रिपुरो उपनिषद् एतन्मूलकत्वेन एव अन्यासाम् उद्धारात् च योगिनी हृयादौ उक्तानाम् इहापि वक्ष्यमाणम् अर्थानाम् अत्रैव स्वारस्यात् च सांख्यायनश्रुतौ चत्वारि ईं बिभ्रति क्षेमयन्तः। ये मंत्र स्मर्यते भवता? चत्वार ईं बिभ्रति क्षेमयन्तः य ईं शृणोत्यलकं शृणोति एवं मंत्राः सन्ति। किन्तु सांख्यायन श्रुतिः किं ऋग्वेदीयः सामवेदीयः इत्यस्यां ऋचि च प्रथममस्या एव उद्धारात् च कादिविद्यायाः प्राधान्यम् इति द्योतयंस्तस्याः प्रतीकमादत्ते। अन्तिमकूटस्य श्रीविद्यार्णवे कर्पात्रस्वामी पादैः चतुर्थस्य पादः अस्य अर्थः तुरीयगायत्र्यार्थः एवं कृतं यत् चतुर्थस्य पादस्य अन्तिमा हृल्लेखा अस्याः परो रजसि इति मन्त्रस्य चतुर्थपादस्य एव वाचिका भवति। अत्र शाखानुरोधेन यत्र शे आदेशः कृतम् परो रजसि शे आदेशः और दक्षिणे कृष्ण यजुर्वेदीय शे आदेशः न भवति। तो तेषां पाठः परो रजसि इत्येव भवति। किन्तु अत्र सम्प्रदायक्रमात् अभियुक्तैः परो रजसे इत्येव शे आदेशपूर्वकम् रजसे इति पाठः स्वीकृतम्। अतएव ये वाञ्छाकल्पलतादौ और यत् अन्यत्रापि वाञ्छाकल्पलतादौ और अस्य किं नामधेयः अन्यत्रापि यत् वाञ्छाकल्पतायां तु नास्ति किन्तु वाञ्छाकल्पतायाम् अपि वर्तते। कथं रामस्वामी महाभागः वाञ्छाकल्पतायां वर्तते और रश्मिमाला मंत्रेषु अपि वर्तते। तत्र शे आदेशपूर्वकं परो रजसे इत्येव पठनीयम् इति अभियुक्तैः सिद्धैः प्राच्यैः एवमेव ईदृशः एव अर्थः स्वीकृतम् अस्ति। कामो योनिः तस्मात् प्रतीकमादत्ते। कामो योनिः कमला वज्रपाणि गुहा हतामात् विश्वाभ्रमिन्द्र पुरुचेषा विश्वमादादिविद्यो सांख्यायन शाखायां
एकसु साङ्ख्यायन तन्त्रं जी वर्तते, परा साङ्ख्यायन स्मृतिः अपि वर्तते, साङ्ख्यायन स्मृतिः अपि वर्तते, जी और एक साङ्ख्यायन शाखा कश्चित् इदानीम् अथर्ववेदस्य मन्ये काचित् साङ्ख्यायन शाखा भवति, तस्मिन् मन्त्राणि अतीव निगूढितानि सन्ति। यथा लौकिके शुक्लयजुर्वेदसंहितायाः अष्टमे अध्याये गायत्री मन्त्रः आयाति। तो मोहित जी, गुहा हसा मातरिश्वा भ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुचेषा विश्वमातादि विद्योम उपरि क्रियते। उपरि अस्य किम् उपरि चाल्यताम् आयेष श्रीविद्या वर्णान् उद्धरति। अब निगूढत्वात् केवलम् अस्य प्राकट्यात् निरयः। जी जी यतो हि श्रीविद्याया मन्त्राणाम् अतीव गोपनीयत्वं मन्यते। जी ककारादि हकारादि वा या काचित् यस्य कस्यापि विद्या स्यात्, त्रिकूटायाः अपि और त्रितार्याः अपि बहु गोपनीयत्वं मन्यते। जी अस्यापि जपः गुरोः सकाशात् दीक्षायाः पुरस्सरम् एव विधानं वर्तते, स्वातन्त्र्येण न। तो क्रोधीशः श्रीकण्ठारूढः कोणत्रयं लक्ष्मी मांसमनुत्तररूढं वाग्भवकूटं परिकीर्तितं प्रथमम्। क्रोधीशः ब्रह्मा ककारः श्रीकण्ठः चकारः। ये मंत्र बीज निघंटु इति ग्रंथे येषां कस्य ककारादीनां कः पर्यायः इति कृत्वा स्वयं ऊहनीयं। कादि विद्या सर्वेभ्यः ज्ञातम् एव। जी कथं रामसलाई महाभाग जी स्वामी पंचदशी सर्वेभ्यः ज्ञातम् एव। जी स्वामी तो अस्य बहु विस्तारः अत्र न क्रियते। हृल्लेखानां तृतीयं तृतीये वियोज्यम् अन्ते स्यात्। श्रीविद्यार्णवनीत्या श्रीविद्यार्णवे अस्य येषां हिरण्यवर्णाम् इति षोडश ऋचानाम् एव अत्र सूत्रं वर्तते पंचदश्यां किञ्चित् क्रियताम् उपरि। हृल्लेखायाः स्वरूपं तु व्योमाग्निर्वामलोचना विद्वन्द्चन्द्ररोधिन्यो नादनादन्तशक्तयः व्यापिका समनूनमन्य इति द्वादश संहतिः। बिन्द्वादीनां नवानां तु समष्टिर्नाद उच्यते। इदानीं हृल्लेखा कूटत्रया अन्तर्भूता हृल्लेखायाः इदानीं विवेचनं क्रियते। हृल्लेखानां हृदि लेखेव जागर्ति। माण्डुके तस्मिन् तल्वकार उपनिषदि वर्तते। तल्वकार उपनिषदे किं वर्तते इत्यनी निमिषदा इत्यनी निमिषदा। ये अनिनिमिषत् इति नाम लेखा तडिल्लेखावत्। तडिल्लेखा तन्वी एकः मन्त्रः अपि आगच्छति। जो हृदि चिद्व्योम्नि चिदाकाशे तडिल्लेखावत्। तडिल्लेखा यथा विद्युल्लेखा वर्तते। हकारे एकः केनचित् वैज्ञानिकेन सह मम एनं विषयम् अधिकृत्य वार्ता अपि अभूत्। सः कथयति एक वैक्यूं भवति हकारः व्योमः। तस्य साम्प्रतिकाः वैज्ञानिकाः क्वाण्टम् वैक्यूम् इति तस्य संज्ञां कुर्वन्ति। तस्मिन् या एक विद्युत् इत्यस्य कश्चित् चार्ज् इति नामधेयः उपलब्धं वैज्ञानिके। चार्ज् कुतस्मात् आगतः इति एतावता एभ्यः तस्य रहस्यं ज्ञातुं न शक्यतम्। अस्माकं शास्त्रे लिखितं हृदि चिन्मात्रे चिदाकाशे लेखैव तडितलेखावत् जागर्ति इति हृल्लेखा। तस्याः स्वरूपं किमस्ति? व्योमाग्निर्वामलोचना। व्योमः बिन्दुः भवति, हकारः रकारः, तस्य अनन्तरं रेफः अग्नि बिन्दु तदनन्तरम् अर्धेन्दु तदनन्तरम् अर्धचंद्र। ये अर्धचंद्र रोधिनी नाद नादांत व्यापिनी व्यापिका समनी उन्मनी इस सर्वापि इमाः कलाः यद्वा आकाश
भेदाः श्रीचक्रे अन्तर्भूताः सन्ति। अस्य वियत् चक्र इति नामधेयः भवति। तत्र मातृ यथा भवति श्रीविद्यायां मातृकाचक्रः रत्नचक्रेश्वरी भवति, ग्रहचक्रेश्वरी भवति, कालचक्रेश्वरी भवति और तत्वचक्रेश्वरी भवति और मूर्तिचक्रेश्वरी भवति, रुद्रचक्रेश्वरी भवति, दिक्चक्रेश्वरी भवति। आसु एका किं नामधेयः व्योमचक्रेश्वरी अपि भवति। व्योमचक्रेश्वरी केवलम् आकाशे स्थूलाकाशे, सूक्ष्माकाशे, चित्ताकाशे, चिदाकाशे, परमाकाशे पंच व्योम पंचकं व्याप्य तस्य अन्तर्भूतायाः चित्शक्त्यात्मिका लेखा जागर्ति, तस्या एव हृल्लेखा इति पर्यायः। अग्निः वामलोचन इकारः अस्य देवी प्रणव इति किं वर्तते देवी सूक्ते दिवाकर जी? ये ज्ञानाम्बुराशयः शब्द ब्रह्ममयी अस्य शब्द ब्रह्मावच्छिन्नं चैतन्यम् अस्य देवी उपनिषदि अपि वर्तते रहस्ये। व्यधिकार संयुक्तं वीतिहोत्र समन्वितम् अर्धेन्दुलसितं देव्याः बीजं सर्वार्थ साधकम् एवं एकाक्षरं ब्रह्म यतया शुद्धचेतसा ध्यायन्ति परमानंद मया ज्ञानाम्बुराशयः। तो यतया योगिनः एवं विधम् अक्षर ब्रह्मणः यशब्द ब्रह्मणः चिन्तनम् अनुसन्धानादिकं कुर्वन्ति। तो अत्र सूक्ष्मतर कालैरुच्चार्य ध्वनि विशेषा वर्ण विशेष अग्रे अस्य एकैकस्य मात्रायाः कस्मिन् चक्रे कति मात्राः भवन्ति एवं कृत्वा आहत्य कति मात्राः भवन्ति अस्य हृल्लेखायाः श्रीचक्रपर्यायत्वम् अपि सूच्यते। तो ये हृल्लेखा मंत्रे दीक्षिताः तेऽपि श्रीविद्यायां दीक्षिताः मन्यन्ते। श्रीविद्या सन्ति किं नामधेय मोहित जी त्रितार्यां दीक्षितः त्रितार्य मध्यवर्ती या हृल्लेखा वर्तते तस्याः प्रसंगः चलति। ध्वनिपदेनैव तन्त्रेषु व्यवहारः च न वर्णत्वम् अर्धचन्द्रादेरिव वाच्यम् बीजबिन्दुध्वनीनां च त्रिकूटेषु ग्रहात्मका। तो त्रिकूटेषु बीजमन्त्रं बिन्दुः ध्वनि च वर्तते। बिन्दु नाम बिन्दुनादो ध्वनि नाद इत्यस्य उपलक्षणं भवति। तन्त्रेषु व्यवहारः न वर्णम् अर्धचन्द्रादेरिति वाच्यम्। अर्धचन्द्रे यतो अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः अस्मिन् अर्धेन्दु वर्तते तस्य वर्णत्वेन तस्य व्यापारः तस्य व्याख्यानं न भवति, तस्य वर्णनं न भवति। अनुस्वार विसर्गादौ उक्तहेतुसत्तेऽपि वर्णत्वस्य इष्टत्वात्। अनुस्वार विसर्गादौ वर्णत्वं भवति किं शब्दशास्त्ररीत्या? रामसलाई जी। स्वरेषु अन्तर्भावः वर्तते खलु चरण? ये आगमेषु यत्र क्वचित् त्रिषष्टिवर्णानां प्रसङ्गः आयाति, अस्माभिः तु 50 वर्णभेद इत्येव आराध्यते। यत्र 64 तत्र अनुस्वार विसर्गयोरपि वर्णत्वेन गणना भवति इत्येव अस्य अभिप्रायः। तो समष्टीनाम् अर्धेन्दु रोधिनी नादनादान्त शक्तिव्यापिनी समनी उन्मना इति नवानां समाहारः समष्टिनाद इति पदेन निर्दिश्यते। इति प्रतिज्ञाया अनुस्वारो विसर्गश्चेति परिगणनं शिक्षायां संगच्छेत। संख्यायाम् अनुस्वारः विसर्गश्च वर्णेषु अन्तर्भूतः। न च तादृशसंख्याविरोधादेव नात्र वर्णत्वम्। अच्छा, वर्णेषु यतो हि शिक्षायां न सन्ति, येषां गणना नास्ति, तर्हि तासां विरोधेन येषां वर्णत्वं भवति इति न वक्तव्यं। न च ताल्वादि परिगणितस्थानानां व्यङ्ग्यत्वाभावात् वर्णत्वं नास्ति।
वर्णत्वं नाम ताल्वादिस्थानेभ्यः अभिव्यङ्ग्याः इव भवितव्यं वर्णेषु तत्रापि वर्णत्वम् एतेषां न व्यभिचरति तदभिव्यज्ञत्वस्य पश्यन्त्यादौ अव्याप्तेः। तत्र अनभिव्यक्तानां नादादीनां वीणानादि और चरमनद्ध वाद्यादीनां वादादिषु अपि येषाम् उत्पत्तिः सम्भवति। अतएव एतेषां अनभिव्यङ्ग्यत्वस्य व्यङ्ग्यत्वानामपि तेषु पश्यन्ति नादे अस्य व्याप्तिः उपलभ्यते। चत्वारि वाक् परिमिता पदानि इति श्रुत्या वर्णसमूहात्मकपदस्य स्पष्टमुक्तत्वात्। यदा अस्य शास्त्रार्थः अस्माभिः अधिगतं शिवदृष्ट्यां पश्यन्त्या सा पश्यन्त्या परामता इति एतावता तो पश्यन्त्याम् अपि अस्य व्याप्तिः उपलभ्यते। अनभिव्यङ्ग्यानाम् अपि पश्यन्त्यां पश्यन्ति दशायाम् अस्य व्याप्तिः उपलभ्यते। अतएव येषां वर्णत्वं नास्ति इति न वक्तव्यम्। अतएव चतुष्षष्टि शास्त्रे नादस्य वर्णनं संगच्छते न च रथघोषवत् पदार्थस्मारकत्वोपपत्तिः। तो येषां नादस्य अर्थवर्णत्वं नादः अर्थात्मकः भवति। नादः अर्थात्मकः भवति रथघोषादिवत् तस्य केवलं पदार्थस्मारकत्वं न भवति। हेषा शब्दं प्रमुच्यतः शृणो धावति इत्यादिवत् हेषा शब्दं शृण्वतः और तस्य धावतः अश्वादीनां किं ध्वनिः वर्तते तेषां क्षुर इत्यादीनां तादृशं पदार्थस्मारकत्वम् एतेषां नास्ति। तत्र हि तत्कालकरणीयत्वसम्बन्धेन माहेन्द्रस्तोत्रोपाकरणस्य स्मृतिविषयतया वाचनिकत्वेन रथघोषसामान्यस्य लोकादिसाधारणस्य स्मारकत्वाभावेन तस्य तत्र शक्तिरयोगात् प्रकृते तु न तथा इति वैषम्यात्। अत्र केवलं वैशिष्ट्यं किमस्ति यत्र शक्तिसंयोगः विद्यते रथघोषादिषु और यत्र किम् येषां ये तथैव ध्वनिः निष्पद्यते तत्र शक्तिसंयोगः नास्ति। शक्ति नाम अर्थस्य संयोजयित्री शक्तिः। येन या शक्तिः शब्दम् अर्थेन संयोजयति सा शक्तिः नादेपि वर्तते। तस्याः संयोगात् एव ऋल्लेखा एष नादादीनां समष्टिनादादीनां वर्णत्वम् एव तावत् वक्तव्यम् इति टीकाकर्तुरभिप्रायः। अग्रे क्रियताम्। प्रथमये अष्टादशवर्णा द्वात्रिंशत्यक्षराणि मध्ये स्युः। प्रथमेन तुल्यमन्त्यं संघातेन अष्टपञ्चाशत् वर्णानाम् एतावता वर्णानां सिद्धिः जाता। इत नादेन संपृक्ता यतो हि शक्तिसम्पर्कः तर्हि नादः अपि वर्ण एव। प्रथमे अष्टादशवर्णा प्रथमे स्वरादिषु अष्टादशवर्णाः पश्चात् द्वात्रिंशदक्षराणि मध्ये स्युः। प्रथमेन तुल्यमन्त्यं संघातेन अष्टपञ्चाशत्। प्रथमकूटे अत्र कूट एव प्रेतं किम् सर्वाणि मातृकाक्षराणि अस्मिन्नेव अन्तर्भूतानि सन्ति। वर्णानां कालानाः एतावता वर्णानां संख्या मात्रं क्रियते। मात्रा द्वितयोच्चार्या कामकला च त्रिकोणा च बिन्दुरहितहृल्लेखा मात्रा कालत्रयोच्चार्या। अन्येषां वर्णानां मात्रा कालो वर्धमात्राया सहितः बिन्दोरर्धं मात्रा परे परे चापि पूर्वा पूर्वार्धाः और संगत्येकलवो नो मात्रा कालो अस्य नादस्य। मात्रायाः लघु अक्षरस्य कालः। मात्रायाः अग्रे वक्ष्यति मात्रा इति किं भवति। कमलदलसंहतीनां कियत् चाशमात्रसूचिना एकेन आप्तेन नातिद्रुतं नातिविलम्बितं येषां भेदनं क्रियते एकैकस्य दलस्य भेदने यावत् कालः लगति तस्य मात्रा इति नामते। हठयोगप्रदीपिकायां तु नातिद्रुतं नातिविलम्बनं जानुं परिक्रम्य एक छोटिका नाने यावत् कालं लगति तस्य एकमात्रा इति नामधेयः। मात्रा लघु अक्षरस्य कालः तद्विगुणो गुरु अक्षरस्य। और वैयाकरणेषु
उष् उष् ऊष् वामेव कालो अस्ति इति उकालो अजरहस्व दीर्घप्लुतः दीर्घप्लुतः स्यात्। उश्च उश्च ऊष् वामेव ऊश्च कालो अस्येति किम् ऊकालः। उकाल तादृश अज् ह्रस्व दीर्घप्लुत संज्ञा स्यात्। जी कालः नाम उच्चारणं, मात्रा उच्चारण लघुक्षरस्य काल उच्चारणे कालः, त्वद्विगुणो गुरुअक्षरस्य उच्चारणे कालः। अत एवं कामकला कमला त्रिकोणा योनिश्च द्विमात्रा। कामकला तृतीयः स्वरः भवति। हृल्लेखायां व्यञ्जनयोर् एका मात्रा, कामकला द्विमात्रे इति तिस्रः मात्रात्रयम्। अन्येषाम् अकाराकारसहितानाम् अस्य तात्पर्यम् ईदृशः वर्तते यत् ह्रीङ्कारमन्त्रस्य उच्चारणे कियत् कालः लगति तस्य गणना क्रियते। तो कामकला जी नाम ईङ्कारः चतुर्थः स्वरः, तस्य तिस्रा मात्रा, और एवं अन्येषाम् अकारादिसहितानां ककारादि दशवर्णानां बिन्दुरपि व्यञ्जनत्वात् अर्धा मात्रा। एकमात्रो भवेद्ह्रस्वः, द्विमात्रो दीर्घ द्विमात्र उच्यते, त्रिमात्रस्तु तो गेयो ऋतुगेयो ऋतोज्ञेयो व्यञ्जनत्वदमात्रकम् इति वर्धमान वचनात् परे परे अर्धचन्द्ररोधिन्यादयः पूर्वपूर्वार्धः। तो एकमात्रायाः ये अत्र आगतः कालपरमाणु किं भवति? अर्धचन्द्रस्य अर्धकाले अर्धकालो रोधिन्या, रोधिन्यार्धकालो नादस्य इत्यादि क्रमेण कालवन्तः। अयं भावः कालपरमाणु लव इति उच्यते। कालस्य एका मात्रा लव भवति। सो लवः कथं तस्य गणना कथं क्रियते? नलिनी पत्रसंहत्या सूक्ष्मसूच्यविभेदने एक सूक्ष्मसूच्या एक नलिनी पत्रसंहत्याः एक दले दले तु यः कालः स कालो लव उच्यते संज्ञतः। अतः सूक्ष्मतरं कालं नोपलभ्यो भृगुद्वः। ये कस्मिंश्चित् आगमे वर्तते भृगुद्वः परशुरामाय भगवान् हरितः कालमानम् उपदिशति। भृगुद्वये अस्मात् सूक्ष्मतरः कालो नोपलभ्यो भृगुद्वः एकस्मिन् पक्षे। द्वितीये पक्षे अस्यापि लव इत्यस्य कञ्चित् द्विसप्तति अधिक 50 एकलवस्य 50तमः कालः भवति समन्याम् उन्मन्याम्। उन्मनी इत्यस्मिन् विलम्बः तु न जातः। षड्वादनपर्यन्तम् इति चिन्तितं। पञ्चवादनतः षड्वादनपर्यन्तम् अच्छा, अनुकूलं यथा स्यात्। षड्वादनात् अधिकं जातं किं समयः? नहीं न जातं न अच्छा, जातं। यत् पञ्च फलानि तावत् एवम् तर्हि अवश्यम् अवश्यं जी कालस्योक्त्या शक्त्यादीनाम्। अच्छा, ये लवः जातं, लवः अधिगतं किं भवति? लवः जी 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 कालस्य परिणामः लवः तस्य। अधिगतम् तो एकमात्रायाः जी 11 वाक्कूटे सार्धा 11 उदिता मध्ये सार्धा 8 शक्तौ एकलवो नीताः एकलव ऊनिता मात्राः। मात्रा इत्यस्य इदानीं एक गणना लघु क्रियते। तो नाद 11 वाक्कूटे मात्रा पुरा मया प्रोक्तं। मात्रा किं भवति? संहत्य 31 मात्रा मन्त्रे लवत्रय न्यूनाः। 31 संहत्य 11 वाक्कूटे सार्धा 11 उदिता मध्ये वाक्कूटे 11 मात्रा भवन्ति। सार्धा अत्र पक्षद्वयः वर्तते। द्वे पक्षे द्वौ पक्षौ। एकस्मिन् पक्षे लव इत्यस्मात् सूक्ष्मतरा मात्रा न भवति, अस्मात् सूक्ष्मतरं कालं नास्ति एव भृगुत्वः। तो एकस्मिन् एव जी लवे यथा श्रूयतां श्रीचक्रस्य जी कल्पना क्रियते, श्रीचक्रम् अवलोक्यतां मनसा एव भाव्यतां। तो अत्र श्रीचक्रस्य जी भूपुरे भवन्ति शताधिक 28 मात्रा भूपुरे भूपुरचक्रे। जी षोडशचक्रे जी भवन्ति जी 64 मात्रा। अष्टदले जी अष्टदले भवन्ति 32 मात्रा। चतुर्दशारे भवन्ति जी 16 मात्राः।
और बहिर्दशारे भवन्ति अष्टौ मात्रा, अभ्यन्तरे भवति चत्वारः मात्रा, अष्टारे भवति द्वे मात्रे, अष्टारचक्रे, त्रिकोणे उन्मन्यां भवति एका मात्रा। इतः परं ये हारीत भृगुसंवादे परशुरामः भगवान् एवं निर्दिष्टः अस्मात् सूक्ष्मतरं कालं न भवति। एक मात्रा इति नामधेयः। मात्रा त्रिकाला अनवच्छिन्न चैतन्यादिपेक्षया भवति। उन्मन्यां यतो हि उन्मनी दशायां कालातीतः भवति, त्रिकालातीतः भवति, अतएव तत्र मात्रा न भवति। द्वितीयपक्षे आहत्य प्रथम द्वितीय तृतीय इति कूटानारभ्य पंचदशी इति मंत्रः उन्मनी विषयत्वात् पंचदश्याः तत्र नियमतः कालः न भवितव्यः। यत् उक्तम् अस्मात् सूक्ष्मतरं कालं नास्ति रघुद्वः, किन्तु अत्र अपरे पक्षे अत्र कालानां गणना क्रियते। एककारादीनाम् उच्चारणे कियत् कालं लगति, हकारादि पुनः किञ्चित् प्रदर्श्यतां, शास्त्रं प्रदर्श्यतां, ग्रन्थः प्रदर्श्यते। एकादश वाक्कूटे, मध्ये एकादश उदिता, एकादश उदिता मध्ये, अन्तिमकूटे अष्टमात्रा भवन्ति। संहत्य एकत्रिंश मात्रा लवे त्रय न्यूनाः। संहत्य आहत्य कति मात्रा भवन्ति? 30 मात्रा। 30 मात्रा त्रिलवन् न्यूनं, किञ्चित् उपरि सार्यताम्। मन्त्रे लवत्रय न्यूनाः, उपरि क्रियताम्। शक्तौ तृतीयकूटे। त्रिषु कूटेषु कालस्य उच्चारणादिकालस्य व्याप्तिः कथं भवति इत्यस्य विवरणम् सप्तमे अष्टमे च वर्तते। अग्रे उपरि सार्यताम्। किञ्चित् अधिकम् इतः यदु जातं चतुष्षष्टि इति नहीं, अग्रे क्रियताम्, अग्रे चाल्यताम्। अग्रे तमेव वर्तते। एकादशवाक्कूटे 19 श्लोकः। 20 पर्यन्तं विचारयिष्यामः, पश्चात् श्वः भविष्यति। कंठे च तालुनि दन्तेषु मूर्धनिनासायां स्पष्ट विवाराद्यन्तरबाह्ये यत्नैः तदक्षरोत्पत्तिः। ककारत्रयम् अकारदशकम् अकारपञ्चकं च कंठे। ककारत्रयं नाम ये एकैकस्मिन् कूटे ककारः वर्तते, अकारः वर्तते, सकारः वर्तते। ककारत्रयम् अकारदशकम्। एक अकारदशकं क इत्यादिषु सर्वत्र क ह इत्यादिषु अकारः अपि एभ्यः अन्तर्भाव्यते। द्वितीयम् अक्षरं कंठतालुनि प्राण्यङ्गत्वादेकवद्भावः। ईकारचतुष्टयं तालुनि इचु यशाणां तालु स्थानं भवति। लकारद्वयं सकारद्वयं च दन्तेषु। इदानीम् उच्चारणकाले येषां स्थानानि, उच्चारणकाले स्थानानि कानि कानि सन्ति एकैकस्य वर्णस्य इत्यस्य विवेचनं क्रियते। उपरि सकारो महाप्राणवन्तौ प्रलयाग्निनिभम्। इदानीम् येषां वर्णः उच्चारणकाले स्थानानि पश्चात् कस्य वर्णः नाम यस्य कस्य येषां वर्णानां स्थितिरूपं कीदृशं भवति तद् इदानीं 20तमे कथयति। प्रलयाग्निनिभं प्रथमं मूलाधारादनाहतं स्पृशति। प्रथमकूटः मूलाधारम् आरभ्य अनाहत पर्यन्तं भवति। मतान्तरे स्वाधिष्ठान मणिपुर पर्यन्तं भवति। ककार एकारयोर् मूलाधारे चिन्तनं क्रियते। ईकार लकारयोर् स्वाधिष्ठाने चिन्तनं भवति। ह्रींकारस्य भवति मणिपूरके भवति, किन्तु अस्य मते अनाहत पर्यन्तं भवति। श्रीमद्वाग्भवकूटैक नहीं, श्रीमद्वाग्भव क्वचित् वर्तते मणिपुरान्तरुदिता विष्णुग्रन्थि विभेदिनी।
जी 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 जी, तो तत्रैव प्रथमकूटं विष्णुग्रन्थिपर्यन्तं भवति। मूलाधारे ब्रह्मग्रन्थिः, तत्र प्रथमः कूटः, परत्र मणिपूरके द्वितीयः। अत्र येषां मतान्तराणि सन्ति, प्रस्थानानि श्रीविद्यायाः अभ्यन्तरे अपि यदा पूर्वमेव प्रोक्तं जी 14 विद्याः सन्ति। एकैकस्य विद्यायाः एकैकायाः विद्यायाः एकैकः आचार्यः भवति और तस्य पृथक् क्रमः भवति। किन्तु इदानीं गुरुपरम्परातः ये श्रीविद्यार्णवरीत्या ये श्री अस्माकं परंपरा आरभति महामहोपाध्याय गोविंद बहुत पूज्याचार्य शिष्य श्री शंकर भगवत्पाद शिष्य श्री किम् आसीत् प्रगल्भाचार्य विष्णुशरवणः येषां गुरुपरम्परा। प्रलयाग्नि तो प्रगल्भाचार्यः, तदनन्तरं श्री विद्यामुनीश्वरः, तदनन्तरम् अस्माकं परम्परया, अस्माकं गुरुपरम्परया यत् आगच्छति अस्माकं, तो तत् एवमेव ऊहनीयं। तत्र प्रलयाग्निनिभं प्रथमं मूलाधारात् अनाहतं स्पृशति, तस्मात् आज्ञाचक्रं, तस्मात् नाम मूलाधारात् आरभ्य आज्ञाचक्रपर्यन्तं द्वितीयं कोटिसूर्यावम्, अस्य सूर्यकुण्डलिनी इति नामधेयः। तस्मात् ललाटान्तं तृतीयं कोटिचन्द्रा। इदानीं जपः क्रियते तदानीम् अस्य ध्यानं क्रियते। माला मणिवदवर्णा क्रमेण भाव्या उपरि उपरि। ये अस्मिन् विधौ दीक्षिताः, यथा मालायाः एकैकीं कृता गुलिका परिवर्त्यते, तदैव ककारः एकारे एकारः, ईकारे ईकारः, लकारे लकारः, ह्रीङ्कारे एवं अन्योन्यसमर्प किम् अस्य किं न्यायः भवति? पिपीलिका सरणिन्यायेन, पिपीलिका सरणिन्यायेन एवं अस्य भावना क्रियते उपरि उपरि यावत् ललाट चक्र पर्यन्तं। तो एतावता एभ्यः मंत्राणाम् उद्धारः श्रीविद्यायाः गायत्र्यार्थपरत्वं, गायत्र्याः तुरीयपादाः एव मुख्यः, तुरीयपादस्य रिल्लेखा इति अर्थः, निगूढोऽर्थः, रिल्लेखायाः किं भवति तात्विकं स्वरूपं, तस्मिन् नवानां मात्राणां सन्निवेशः कथं भवति, एकैकायाः मात्रायाः गणनाकालस्य गणना कथं भवति, कूटत्रयेषु कूटत्रयाणाम् उच्चारणकालः कीदृशः भवति, येषाम् उच्चारणकाले सर्वान्ते येषां कण्ठताल्वादिस्थानेषु उच्चारणस्थानं किं भवति, येषां रूपं किं भवति, मूलाधारात् आरभ्य मणिपूरपर्यन्तं प्रथमकूटस्य भावना कथं प्रलयाग्नि रूपेण कोटिसूर्या प्रकाशात्मकेन यद्वा चंद्रांशु शीतलत्वेन चंद्रांशु शीतलवत् तृतीयकूटस्य भावना क्रियते। 20 श्लोकपर्यन्तम् अस्य मीमांसा जाता, अग्रे श्वः भविष्यति। ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालां मृतकलशविद्यां